द्वितयसचिवस्य प्रभवतो विवर्तायस्यैते यदनिलतेजोपमनयः यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्मा परिमितसुखज्ञानममृतम्। गते सप्ताहे समन्वयाधिकरणस्य पाठः आरब्धः। तत्र पूर्वपक्षस्य कश्चिदंशः अस्माभिः तस्मिन् पाठे श्रुतः आसीत्। किं तत्र अस्माभिः पठितम् इति किञ्चित् स्मारयामि, अग्रिमं विचारं प्रति अनन्तरं प्रविशामि। तत्र इत्थं विचारः प्रवर्तते। शास्त्रयोनित्वाधिकरणस्य द्वितीये वर्णके ब्रह्मणः शास्त्रप्रमाणकत्वं प्रतिज्ञातम्। ब्रह्म शास्त्रैकगम्यम् इति तत्र प्रतिज्ञा कृता। हेतुना साध्यं न साधितम्। अतः तत्र आक्षेपः संभाव्यते। शास्त्रप्रमाणकत्वं यत् ब्रह्मणः त्वया उच्यते तत् तथा नास्ति। वेदान्तैः ब्रह्म नैव तात्पर्येण प्रतिपाद्यते इति तत्र आक्षेपः कर्तुं शक्यते। तस्य आक्षेपस्य समाधानम् अस्मिन् अधिकरणे अस्माभिः पठनीयमस्ति। ब्रह्मणः शास्त्रप्रमाणकत्वम् अस्त्येव। वेदान्तानाम् अद्वितीये ब्रह्मणि समन्वयो भवति। तात्पर्येण अखण्डं ब्रह्म अत्र प्रतिपाद्यते इति एतदुपपादयितुम् अस्य अधिकरणस्य आरम्भः। तत्र पूर्वपक्षग्रन्थः पूर्वपक्षः सूत्रकारैः न उपनिबद्धः वर्तते। अतः सः सूत्रात् बहिरेव अस्माभिः ज्ञातव्यः इति भामतीकारैः निर्दिष्टम्। उत्सूत्रं पूर्वपक्षम् आरचयति इति उक्तं तैः। उत्सूत्रम् इत्युक्ते सूत्रात् बहिः। तर्हि स्वयम् अस्माभिः सिद्धान्तग्रन्थं दृष्ट्वा अस्माभिः पूर्वपक्षः कीदृशः स्यात् इति स्वयं उन्नेयः पूर्वपक्षः वर्तते। कः पूर्वपक्षः आसीत् इत्युक्ते सरलया भाषया वक्तव्यं चेत् वेदान्ताः यदि शुद्धबुद्धमुक्तस्वभावम् उदासीनं भूतं ब्रह्म प्रतिपादयन्ति तर्हि वेदान्तानां प्रामाण्यं न स्यात्। किमर्थं वेदान्तानां प्रामाण्यं न स्यात् इत्युक्ते वेदान्तर्गतानां वेदान्तानां प्रामाण्यं वक्तव्यं चेत्, प्रमाजनकत्वं वक्तव्यं चेत् प्रयोजनवदर्थबोधकत्वम् अपेक्षितम्, अनधिगतार्थबोधकत्वम् अपेक्षितम्। यदि उपेक्षणीयं ब्रह्म वेदान्तैः प्रतिपाद्यते तर्हि हेयत्वम् अपि तस्मिन् नास्ति, उपादेयत्वम् अपि तस्मिन् नास्ति, किन्तु उपेक्षणीयत्वं वर्तते इति एतत् किं भवति इत्युक्ते अप्रयोजनत्वं स्यात् वेदान्तानां। प्रयोजनवदर्थः कोऽपि न बोधितः स्यात् वेदान्तैः, किन्तु उपेक्षणीयं ब्रह्म बोधितं। किञ्च इदं ब्रह्म यदि भूतम् अर्थात् परिनिष्ठितं वस्तु, सिद्धं वस्तु, तर्हि तदवश्यं प्रमाणान्तरस्य विषयो भवति इति अस्माभिः ज्ञातमस्ति इति कृत्वा अनधिगतार्थबोधकत्वं वेदान्तानां न स्यात्। प्रत्यक्षादिप्रमाणान्तरेण गृहीतम् एव ब्रह्म पुनः वेदान्तैः बोध्यते इति मानान्तरेण गृहीतमेव अर्थं पुनर्बोधयन्ति वेदान्ताः इति कृत्वा वेदान्तानाम् अनुवादकत्वं स्यात्, अनुवादकत्वलक्षणमप्रामाण्यं स्यात् इति पूर्वपक्षिणा उक्तम्। किञ्च पूर्वपक्षिणः अत्र मीमांसकाः, तैः वेदान्तानाम् अप्रामाण्यं भवतु इति स्वयमपि स्वीकर्तुं न शक्यते खलु। तैरपि वेदान्तानां प्रामाण्यं संरक्षणीयं वर्तते।
तदर्थं ते उपायमेकं वदन्ति विधिशेषत्वं भवतु इत्युक्ते यथा अर्थवादवाक्यानां प्रामाण्याय तैः किं क्रियते इत्युक्ते विधिना एकवाक्यत्वं स्वीकृत्य अर्थः निरूप्यते विधि संस्पर्शमन्तरेण कस्यापि वाक्यस्य प्रामाण्यं वक्तुं न शक्यते इति तदीय सिद्धान्ते स्थितिः वर्तते। अतः वेदान्तानामपि प्रामाण्यं वक्तव्यं चेत् विधि संस्पर्शः कश्चिदपेक्षितः। कथं तत्र अर्थः वर्णनीयः इत्युक्ते विध्यपेक्षित कर्तृसमर्पकत्वं वेदान्तानां भवतु अथवा देवता प्रतिपादन परत्वं वेदान्तानां भवतु तथा सति विधि संस्पर्शो लभ्यते प्रामाण्यं च वक्तुं शक्यते। यदि तु विधिकाण्डम् इत्युक्ते कर्मकाण्डं बहु दूरे वर्तते वेदान्ताः अत्यन्तं व्यवहिताः सन्ति कथं तयोरेकवाक्यत्वं स्वीकर्तुं शक्यते इति यदि शङ्का स्यात् तर्हि वेदान्तेष्वपि तत्र तत्र उपासना विधयः श्रूयन्ते खलु तर्हि तादृश विधिशेषत्वम् अत्र स्वीकर्तुं शक्यते तथा च प्रामाण्यम् उपपादयितुं शक्यते। क्रियार्थत्वम् अपेक्षितं सर्वेषां वेदवाक्यानां प्रामाण्यम् अपेक्षितं चेत् क्रियार्थत्वम् अपेक्षितं साक्षात् परम्परया वा क्रियाबोधकत्वम् अपेक्षितम् इति स्थितिः। तर्हि वेदान्तानां प्रामाण्यं रक्षणीयं चेत् भवता तथैव कर्तव्यम् इति पूर्वपक्षी अस्मान् उपदिशति। एतावान् ग्रन्थः एतावान् विचारः अस्माभिः गतपाठे कृतः आसीत्। एतदुपरि इतोपि पूर्वपक्षः न समाप्तः वर्तते मध्ये काचित् अवान्तरशङ्का केनचित् कर्तुं शक्यते तं भागम् अद्य पश्यामः। अन्ततो गत्वा अस्माभिः इदं चिन्तितमासीत् तस्मात् तत्तद्विहित कर्मापेक्षित कर्तृदेवतादि प्रतिपादन परत्वेनैव क्रियार्थत्वम् यदि तु असन्निधानात् तत्परत्वं न रोचयन्ते ततः सन्निहित उपासनादि क्रियापरत्वं वेदान्तानाम् एवं हि प्रत्यक्षाद्यनधिगत गोचरत्वेन अनपेक्षतया प्रामाण्यं च प्रयोजनवत्वं च सिद्ध्यति इति तात्पर्यार्थः। अनन्तरं पारमर्शसूत्रोपन्यासस्तु पूर्वपक्षदारभ्याय अनर्थक्यं च अप्रयोजनवत्वं सापेक्षतया प्रमा अनुत्पादकत्वं च अनुवादकत्वम् इति भावः। ततः परं ग्रन्थस्य विभागः कृतः किं ग्रहणकभाष्यं किं विस्तरेण तस्य उपपादनमिति। अतः इत्यादि वान्तं ग्रहणकवाक्यम् अस्य विभागभाष्यं न हि इत्यादि उपपन्नाः वा इत्यन्तम्। एतावत्पर्यन्तं गते पाठे अस्माभिः चिन्तितमासीत्। इतः परं कश्चित् मीमांसा विचारः वर्तते सम्यक् श्रद्धया श्रूयते चेत् अवगन्तुं शक्यते। एतावता किं जातमासीत् इत्युक्ते वेदान्तानां प्रामाण्यं भवेत् चेत् विधिसंस्पर्शः अपेक्षितः इति पूर्वपक्षिणा उक्तम्। तत्र एका शङ्का कर्तुं शक्यते वेदान्तानां प्रामाण्याय विधिसंस्पर्शः अपेक्षितः इति तव आग्रहः किल अत्रापि विधिरस्ति इति वक्तुं शक्नुमः वयम्। अत्रापि ब्रह्मविधिरस्तु इति कश्चित् शङ्कां करोति। कर्मविधिः भवति उपासनाविधिः भवति ब्रह्मविधिः कुतः न भवति। यागविधिः यागे प्रमाणं तद्वत् ब्रह्मविधिः ब्रह्मणि प्रमाणम्। स्वर्गार्थं यागो विधीयते मोक्षार्थं ब्रह्म विधीयते इति भवतु। विधिसंस्पर्शः अपेक्षितः वेदान्तानां तावदेव किल तर्हि अत्रापि वेदान्तेष्वपि ब्रह्मविधिर्भवतु इति काचित् शङ्का कर्तुं शक्यते। तत्र झटिति एकः प्रश्नः उदेति क्रिया विधातुं शक्यते। क्रियाविधिः इति सम्यक् उपपद्यते उपासनमपि मानसं कर्म तत्रापि विधिरुपपद्यते। ब्रह्मविधिः इत्यस्य कोऽर्थः इत्युक्ते को नाम विधिः इति सम्यक् ज्ञातव्यम् अस्माभिः। मीमांसकैः कः विधिः इति प्रकरणग्रन्थेषु उक्तं वर्तते। अज्ञातार्थज्ञापको वेदभागो विधिः स च चतुर्विधः उत्पत्तिविधिः विनियोगविधिः प्रयोगविधिः अधिकारविधिश्चेति। इदानीं ब्रह्मणि यद्यपि
विनियोगविधिः अधिकारविधिः प्रयोगविधिः न सम्भवति तथापि उत्पत्तिविधिर्भवितुमर्हति कर्मस्वरूपमात्रबोधको विधिरुत्पत्तिविधिः इति तैरुक्तं किल तर्हि अज्ञातार्थज्ञापकत्वं यस्य वर्तते तस्य विधित्वं वर्तते इदानीं ब्रह्म प्रमाणान्तरेण अत्यन्तमेव अज्ञातमिति कृत्वा तादृशं ब्रह्म ज्ञापयन्ति वेदान्ताः इति कृत्वा वेदान्ताः अपि उत्पत्तिविधिस्थानीयाः भवितुमर्हन्ति अज्ञातार्थज्ञापकत्वं तेषु वर्तते इति आशयेन एका शङ्का वर्तते अक्रियार्थत्वेपि अत्र ब्रह्मणः स्वरूपविधिः भवितुम् अर्हति कथम् इत्युक्ते उत्पत्तिविधिः ब्रह्मणि स्वीकर्तुं शक्यते अज्ञातार्थज्ञापकत्वं तस्य ब्रह्मबोधकवाक्यस्य वर्तते तस्मात् ब्रह्मणि अयम् उत्पत्तिविधिः इति स्वीकर्तुं शक्यते इति आशयः वर्तते पश्यन्तु अप्रवृत्तप्रवर्तनमेव अपेक्षितमिति नास्ति अज्ञातार्थज्ञापकत्वं यत्र अस्ति तस्यापि विधित्वम् अङ्गीकृतं मीमांसकैः इति आशयेन इयं शङ्का योजनीया पङ्क्तिं पठामि प्रश्नस्तु सरलः वर्तते उत्तरं किञ्चित् चिन्तनीयमस्ति अस्माभिः स्यादेतत् इति आरभ्यते शङ्का अस्माभिः यत् PDF शेर् कृतमासीत् तत्र पेज् नम्बर् 100 शतसङ्ख्याकं पुटं वर्तते स्यादेतत् अक्रियार्थत्वेपि ब्रह्मस्वरूपविधिपरा वेदान्ता भविष्यन्ति इति इयं प्रतिज्ञा अस्तु ब्रह्मस्वरूपविधिपराः वेदान्ताश्चेत् तेन किमागतम् इत्युक्ते विधिसंस्पर्शः लब्धः प्रामाण्यं रक्षितुं शक्यते तदेव अग्रे उक्तं तथा च विधिनात्वेकवाक्यत्वात् इति राद्धान्तसूत्रमनुग्रहीष्यते इदं किञ्चित् ज्ञातव्यं तत्र पूर्वमीमांसकानाम् अर्थवादाधिकरणम् इति यत् वर्तते तत्र पूर्वपक्षसूत्रम् आसीत् आम्नायस्य क्रियार्थत्वात् आनर्थक्यम् अतदर्थानाम् इत्यादि तत्रैव सिद्धान्तसूत्रं वर्तते विधिनात्वेकवाक्यत्वात् स्तुत्यर्थेन विधीनां स्युः इदानीम् अर्थवादवाक्यानां प्रामाण्यं भवेत् चेत् किं कर्तव्यं विधिना एकवाक्यता स्वीकर्तव्या विधिना सह एकवाक्यत्वम् अर्थवादवाक्यानां स्वीक्रियते चेत् अर्थवादवाक्यानां प्रामाण्यं वक्तुं शक्यते तर्हि एतादृशः सिद्धान्तः संरक्षणीयः चेत् किं क्रियताम् ब्रह्मणि उत्पत्तिविधिरस्ति इति अङ्गीक्रियताम् इति आशयः अक्रियार्थत्वेपि ब्रह्मस्वरूपविधिपराः वेदान्ताः भविष्यन्ति तथा च विधिनात्वेकवाक्यत्वात् इति राद्धान्तसूत्रमनुग्रहीष्यते राद्धान्तसूत्रम् इत्युक्ते सिद्धान्तसूत्रम् इति आशयः तदेव अग्रे उपपादयन्ति न खलु अप्रवृत्तप्रवर्तनमेव विधिः उत्पत्तिविधेः अज्ञातज्ञापनार्थत्वात् कः उत्पत्तिविधिः अज्ञातार्थज्ञापकः वेदभागः उत्पत्तिविधिरित्युच्यते केवलम् अप्रवृत्तप्रवर्तनमेव विधिः इति मीमांसकैरपि न उक्तम् अज्ञातार्थज्ञापनार्थत्वं यस्य विधेः वर्तते तत्र अर्थसङ्ग्रहः वा मीमांसा परिभाषा वा भवद्भिः तत्र आलोच्यते चेत् इदम् अवगन्तुं शक्यते कर्मस्वरूपमात्र बोधको विधिः उत्पत्तिविधिः यथा अग्निहोत्रं जुहोति इत्यादि वचनानि तत्र सन्ति तर्हि उत्पत्तिविधेः अज्ञातार्थज्ञापनार्थत्वं वर्तते ब्रह्मणि उत्पत्तिविधिरस्ति इति वक्तुं शक्यते किमर्थम् अज्ञातं ब्रह्म वेदान्तैः ज्ञाप्यते इति कृत्वा पश्यन्तु वेदान्तानां च अज्ञातं ब्रह्म ज्ञापयतां तथा भावात् इत्युक्ते तथात्वात् तथात्वात् इत्युक्ते उत्पत्तिविधित्वात् उत्पत्तिविधिः अज्ञातम् अर्थं ज्ञापयति इदानीं ब्रह्मबोधकं वाक्यमपि अज्ञातं ब्रह्म बोधयति तस्मात् किं स्वीकर्तव्यं तस्य वाक्यस्य उत्पत्तिविधित्वमस्ति इति स्वीकर्तव्यम् इति आशयः शङ्का कर्तुः पश्यन्तु उत्पत्तिविधेः अज्ञातज्ञापनार्थत्वात् वेदान्तानां च अज्ञातं ब्रह्म ज्ञापयतां तथा भावात् इत्यत आह न च परिनिष्ठिते वस्तुस्वरूपे विधिः सम्भवति क्रिया विषयत्वाद् विधेः इति
तस्य समाधानम् अस्याः शङ्कायाः इदं समाधानं परिनिष्ठिते वस्तुस्वरूपे विधिः न सम्भवति कुतः क्रियाविषयत्वाद् विधेः इति। अयं पूर्वपक्षी इदम् उपपादयति ब्रह्मणि उत्पत्ति विधिरपि नास्ति यतोहि विधिरित्युक्ते तत्र काचित् क्रिया अपेक्षिता क्रिया एव विधातुं शक्यते सिद्धं वस्तु विधातुं न शक्यते इति आशयः सरलया भाषया वक्तव्यं चेत् मीमांसक भाषया वक्तव्यं चेत् किं कर्तव्यम् इत्युक्ते अग्रिमः ग्रन्थः पठनीयः। इदानीम् अस्माभिः कस्याः पङ्क्तेः अर्थः चिन्त्यते न च परिनिष्ठिते वस्तुस्वरूपे विधिः सम्भवति क्रियाविषयत्वाद् विधेः इत्यस्याः भाष्यपङ्क्तेः अर्थः चिन्तनीयः अस्ति। क्रियाविषयत्वाद् विधेः इत्युक्ते कः अभिप्रायः इत्युक्ते क्रमेण ते उपपादयन्ति। अस्माभिः तु तत्र विस्तरेण ज्ञानार्थं यत्नः कर्तव्यः। समग्रोऽपि मीमांसकानां विचारः सम्यक् श्रूयताम्। अनागत उत्पाद्य भाव विषयः एव सर्वो विधिः उपेयः। सर्वोऽपि विधिः भाव विषयः अनागत उत्पाद्य भाव विषयः एव सर्वो विधिरुपेयः। इदानीं पश्यन्तु आदौ भावः इत्यनेन भावना स्वीकर्तव्या अस्ति। भवन्तः मीमांसक ग्रंथ परिचयवन्तः चेत् इदम् अवगन्तुं शक्यते का नाम भावना इत्युक्ते भवितुर्भवनानुकूलो भावयितुर्व्यापार विशेषो भावना इति उच्यते। सा च शाब्दी भावना आर्थी भावना इति द्वैविध्यमापन्ना वर्तते भावना। अत्र प्रकृते भावना इत्युक्ते आर्थी भावना आर्थभावना स्वीक्रियताम्। इदानीम् आर्थभावना इत्यस्य कोऽर्थः इति किञ्चित् अहं समग्रं नाम भावनायाः लक्षणं तस्य द्वैविध्यं कथं भावना इत्येतत् सर्वं न निरूपयितुम् इच्छामि। प्रकृतस्थले अपेक्षितः अंशः केवलं मया उच्यते। आर्थभावना इत्यस्य सरलया भाषा प्रकृत उपयोगी अर्थः वक्तव्यः चेत् पुरुषस्य प्रयत्नः इति स्वीक्रियताम्। व्यापारः प्रयत्नः कृतिः इत्यादि पदैः आर्थ्यभावना विवक्षिता अस्ति। इदानीं पुरुषप्रयत्नो नाम कः इत्युक्ते नैयायिकैः 24 गुणाः स्वीकृताः खलु। तत्र बुद्ध्यादयः 8 आत्ममात्र विशेषगुणाः सन्ति। तत्र अयं प्रयत्नः इयं कृतिः अयं पुरुषव्यापारः अन्तर्भवति। जानाति इच्छति यतते चेष्टते इति कश्चित् क्रमः अस्ति। तत्र यतते इति वर्तते खलु। पुरुषः आदौ जानाति अनन्तरम् इच्छति अनन्तरं प्रयत्नं करोति। इदानीम् अयं यः प्रयत्नः सः आत्मगुणः इति नैयायिकाः वदन्ति। पूर्वोत्तरमीमांसकास्तु अन्तःकरणधर्मः इति वदन्ति। तत्र अस्माकं विशेषो इदानीं न आदरणीयः वर्तते। प्रयत्नः कृतिः इति यः पदार्थः शास्त्रे प्रसिद्धः वर्तते सः पदार्थः एव भावना इति पदेन प्रकृते अपेक्षितः अस्ति अस्माकं। भावनायाः विषयः कः इत्युक्ते पश्यन्तु किञ्चित् कर्मैव नाम अहं प्रयत्नं करोमि कश्चित् प्रयत्नः मया क्रियते चेत् सः प्रयत्नः किं विषयकः प्रयत्नः क्रिया तत्र भावनायाः विषयो भवति। प्रयत्नेन आत्मगुणेन वा अन्तःकरणधर्मेण प्रयत्नेन मया किं कर्तुम् इष्यते कर्म क्रिया काचित् कर्तुं प्रयत्नं कृत्वा किं सिद्धे वस्तुनि मया प्रयत्नं कृत्वा किमपि कर्तुं शक्यते वा। यत् साध्यं वर्तते या काचित् क्रिया वर्तते कर्म वर्तते तत्सर्वं प्रयत्नस्य विषयो भवितुम् अर्हति। तर्हि भावना विषयः इत्युक्ते क्रिया सर्वोऽपि विधिः क्रियाविषये एव अस्माभिः अंगीकर्तुं शक्यते इति स्थितिः। तत्र इतोपि टेक्निकल पारिभाषिकं वक्तव्यं चेत् आख्यातार्थ यजति यजेत अथवा यजति इति पदं वर्तते चेत् आख्यातार्थः भावना। भावनायाः विषयः कः प्रयत्नस्य विषयः कः इत्युक्ते धात्वर्थः। सः धात्वर्थः क्रिया। तर्हि यागविषयिणी कृतिः यागविषयकः प्रयत्नः इति तत्र अस्माभिः व्यवहारः कर्तुं शक्यते। इदं किञ्चित् मनसि स्थापयित्वा एतादृशी या पङ्क्तिरस्ति तस्याः समन्वयः अस्माभिः कर्तव्यः वर्तते। अनागत उत्पाद्य भाव विषयः एव हि सर्वो विधिः
उपेयः क्रियाविषयत्वाद् विधेः इत्यस्य अर्थः अनागतः अत एव उत्पाद्यः क्रिया वा कर्म वा भावनायाः विषयो यः सः अनागतः एतावता न सिद्धः वर्तते न उत्पन्नः वर्तते उत्पादनीयः वर्तते इति अत्र अर्थः अनागत उत्पाद्य भाव विषयो हि सर्वो विधिरुपेयः तत्र किञ्चित् निरूपणम् अधिकार विनियोग प्रयोग उत्पत्ति रूपाणां परस्पर अविनाभावात् सिद्धे च तेषाम् असंभवात् पश्यन्तु अधिकार विधिः विनियोग विधिः प्रयोग विधिः उत्पत्ति विधिः इति विधि चतुष्टयं वर्तते किन्तु अत्र एकः सूक्ष्मांशः अस्माभिः ज्ञातव्यः वर्तते कः सूक्ष्मांशः इत्युक्ते केवलम् अज्ञातं कर्मस्वरूपं बोध्यते चेत् पर्याप्तं नास्ति उत्पत्ति विधि मात्रेण कस्यापि चारितार्थ्यं नास्ति विधि चतुष्टयमप्यपेक्षितम् किञ्च एकस्यैव वाक्यस्य चतुर्विध विधित्वम् अपि संभवति एकेनैव वाक्येन अधिकारः अपि बोधयितुं शक्यते फलमपि बोधयितुं शक्यते तत्र अनुष्ठापनम् अपि कारयितुं शक्यते कर्मस्वरूपमपि बोधयितुं शक्यते इति स्थितिः किन्तु यदा बहूनि वाक्यानि सन्ति बहूनि वाक्यानि उपलभ्यन्ते तदा वाक्यानां प्रत्येकं वाक्यानां सार्थक्यं भवतु इत्येतदर्थम् एकैकं वाक्यम् एकैकं भारं वहति अहम् उत्पत्तिविधिर्भवामि अयं विनियोगविधिर्भवतु सः प्रयोगविधिर्भवतु इति तत्र ऐरं तात्पर्यं भिद्यते वस्तुतः किं चिन्तनीयं यत्र बहूनि वाक्यानि न उपलभ्यन्ते तत्र एकेनैव वाक्येन प्रयोगः अपि बोधयितुं शक्यते अङ्गत्वमपि बोधयितुं शक्यते अधिकारोऽपि बोधयितुं शक्यते कर्मस्वरूपमपि बोधयितुं शक्यते किन्तु यत्र बहूनि वाक्यानि उपलभ्यन्ते तत्र एकैकं भारम् एकैकं वाक्यं वहति इति स्थितिः तदानीं किम् अस्ति यदि तु वाक्यान्तरं नोपलभ्यते तर्हि एकेनैव वाक्येन सर्वमिदं विधातुं शक्यते कोऽपि वाक्यभेदो नास्ति इति स्थितिः तादृशस्थले प्रयोग विशिष्ट उत्पत्तिविधिः अधिकार विशिष्ट उत्पत्तिविधिः इत्यादि व्यवहारः चलति इदानीं पश्यन्तु प्रकृतं वाक्यं पठामः अधिकार विनियोग प्रयोग उत्पत्ति रूपाणां परस्पर अविनाभावात् परस्पर अविनाभावः इत्यस्य कोऽर्थः नियमेन एकत्रैव सन्ति यस्मिन् वाक्ये उत्पत्ति विधित्वं वर्तते तस्मिन् वाक्ये प्रयोग विधित्वमपि वर्तते अधिकार विधित्वमपि वर्तते विनियोग विधित्वमपि वर्तते एकेनैव वाक्येन विधि चतुष्टयस्यापि कार्यं कर्तुं शक्यते तेषां परस्परम् अविनाभावः वर्तते नियमेन एकत्र स्थितिः वर्तते किन्तु यदा बहूनि वाक्यानि सन्ति तदा ऐदम्पर्यम् अस्य वाक्यस्य अत्रैव तात्पर्यं तस्य वाक्यस्य अन्यत्रैव तात्पर्यम् इति विविच्य प्राप्त विवेक न्यायेन तत्र अस्माभिः उच्यते पश्यन्तु सिद्धे सिद्धे च तेषाम् असम्भवात् इति इत्यस्य अर्थम् अनन्तरं पश्यामः यतोहि ब्रह्म विषये तदागच्छति पुनः प्रथमतः पठामि सरलः विचारः अनागत उत्पाद्य भाव विषयः एव हि सर्वो विधिरुपेयः अधिकार विनियोग प्रयोग उत्पत्ति रूपाणां परस्पर अविनाभावात् सिद्धे च तेषाम् असंभवात् तद्वाक्यानां तु ऐदम्पर्यं भिद्यते इदं मम विवक्षितमस्ति यद्यपि एकेन वाक्येन विधि चतुष्टयस्यापि कार्यं कर्तुं शक्यते इदानीं विधि चतुष्टयस्य कार्यं किम् इत्युक्ते तत्र टीकां पश्यामः चेत् अवगन्तुं शक्यते उत्पत्ति विधिना स्वरूप ज्ञापनं कर्तव्यं विनियोग विधिना इष्टसाधनत्वं ज्ञापनीयं प्रयोग विधिना कृतिसाध्यत्वं ज्ञापनीयम् एकमेव वाक्यम् इदं सर्वमपि कार्यं कर्तुं शक्नोति तथापि यत्र बहूनि वाक्यानि उपलभ्यन्ते तदानीम् इदं वाक्यम् उत्पत्तिमात्रं बोधयति तद्वाक्यं कृतिसाध्यत्वं बोधयति अपरं वाक्यं तत्र इष्टसाधनत्वं ज्ञापयति इति अस्माभिः पाश्चात्यैः तत्र व्यवस्था क्रियते तदेव उक्तं तद्वाक्यानां तु ऐदम्पर्यं भिद्यते ऐदम्पर्यं तात्पर्यम् इति अर्थः इदं परता एतत् परता इति बोधयितुम् ऐदम्पर्यम् इति पदं वर्तते पश्यन्तु उदाहरणं ते एव वदन्ति यथा अग्निहोत्रं जुहुयात् स्वर्गकामः इत्यादिभ्यः अधिकार विनियोग प्रयोगाणां प्रतिलम्भात्
अग्निहोत्रं जुहोति इति उत्पत्तिमात्र परं वाक्यं न तु अत्र विनियोगादयः न सन्ति सन्तः अपि अन्यतो लब्धत्वात् केवलम् अविवक्षिताः। कोऽर्थः? अग्निहोत्रं जुहोति इति एकं वाक्यं वर्तते। इदम् उत्पत्तिविधेः उदाहरणत्वेन सर्वेषु प्रकरणग्रन्थेषु प्रसिद्धं वाक्यम्। अग्निहोत्रं जुहोति इति उत्पत्तिविधिवाक्यम् इत्युक्ते कर्मस्वरूपमात्रमत्र बोध्यते। किन्तु ये मीमांसाच्छात्राः सन्ति तान् पृच्छन्तु, अत्र अन्ये विधयः न सन्ति वा? इदम् उत्पत्तिविधिपरत्वमेव अस्य वाक्यस्य वर्तते वा इत्युक्ते तथा न, अत्र विनियोगादयः अपि सन्ति। इदमेव वाक्यं विनियोगविधिरपि भवति, प्रयोगविधिरपि भवति, अधिकारविधिरपि भवति। किन्तु तद्बोधयितुम् अन्यद् वाक्यं यदि वर्तते तर्हि अग्निहोत्रं जुहोति इत्यनेन अन्येषां वाक्यानां यत् कार्यं तत् न क्रियते, अविवक्षिताः ते भवन्ति, तत्र ततः ज्ञातुं न शक्यन्ते इति आशयो न। पश्यन्तु, यथा अग्निहोत्रं जुहुयात् स्वर्गकामः इत्यादिभ्यः इति अन्यद्वचनम्, अग्निहोत्रं जुहुयात् स्वर्गकामः इति एकं वाक्यम्, अग्निहोत्रं जुहोति इति अपरं वाक्यम्। इदानीं प्रथमं मया यद्वाक्यम् उक्तम्, अग्निहोत्रं जुहुयात् स्वर्गकामः इति वाक्येन अधिकारोऽपि ज्ञातुं शक्यते, विनियोगविधिरपि अस्ति, अयं प्रयोगविधिरपि भवति इति स्थितिः। यथा अग्निहोत्रं जुहुयात् स्वर्गकामः इत्यादिभ्यः अधिकारविनियोगप्रयोगाणां प्रतिलम्भात् इत्युक्ते लाभात् उपलम्भः अस्ति इति कृत्वा अग्निहोत्रं जुहोति इति उत्पत्तिमात्रपरं वाक्यम् इति स्वीक्रियते। न तु अत्र विनियोगादयः न सन्ति, विनियोगादयः अत्र न सन्ति इति न इति योजना तस्मिन् वाक्ये, किन्तु विनियोगादयः अपि सन्ति, ते अविवक्षिताः भवन्ति इति आशयः। सन्तोपि अन्यतो लब्धत्वात् केवलम् अविवक्षिताः। तर्हि किं? सर्वत्रापि केवलम् उत्पत्तिविधिरस्ति इत्येतावता वाक्यस्य सार्थक्यं नास्ति। विधिचतुष्टयमप्यपेक्षितम्। इदानीं ब्रह्मणि विधिचतुष्टयं भवति वा? ब्रह्मणः अनुष्ठानं कर्तुं शक्यते वा? न शक्यते। तर्हि तत्र प्रयोगविधिर्नास्ति। तर्हि उत्पत्तिमात्रपरं वचनं भवतु, ब्रह्मविधिः अस्तु, अज्ञातं ब्रह्म ज्ञापयति वेदान्तवाक्यं, तस्मात् वेदान्तवाक्यम् उत्पत्तिविधिर्भवतु इति त्वया शङ्का कृता खलु? तथा शङ्का कर्तुं न शक्यते, यतोहि उत्पत्तिविधिमात्रेण कस्यापि चारितार्थ्यं नास्ति, विधिचतुष्टयमप्यपेक्षितम् इति स्थितिः। तर्हि इदानीं किं जातम् इति ते एव वदन्ति। तस्मात् भावना विषयो विधिः न सिद्धे वस्तुनि भवितुम् अर्हति। भावना विषयो विधि इत्युक्ते तत्र धात्वर्थः क्रिया अपेक्षिता, काचित् धात्वर्थः क्रिया काचित् अपेक्षिता, सिद्धे वस्तुनि विधिचतुष्टयं नैव भवितुम् अर्हति इति स्थितिः। तस्मात् भावना विषयो विधिः न सिद्धे वस्तुनि भवितुम् इत्युक्ते उत्पत्तिविधिरपि सिद्धे वस्तुनि नास्ति, यतोहि उत्पत्तिविधिमात्रेण कस्यापि चारितार्थ्यं नास्ति, विधिचतुष्टयमप्यपेक्षितं। विधिचतुष्टयस्यापि यत् कार्यं वर्तते, इष्टसाधनत्वज्ञापनं, फलज्ञापनं, कृतिसाध्यत्वज्ञापनं, स्वरूपबोधनम्, एतत् सर्वम् अपि कर्तव्यमस्ति। तत्र पृथक् वाक्यमस्ति चेत् पृथक् विधयः भवन्तु, एकमेव वाक्यमस्ति चेत् एकेनैव विधिना सर्वं कर्तव्यम् इत्यस्यां स्थितौ स्वरूपमात्रबोधकं ब्रह्मबोधकम् एकं वाक्यम् उत्पत्तिविधिर्भवतु इति शङ्का नैव कर्तव्या इति आशयः। तस्मात् भावना विषयो विधिः न सिद्धे वस्तुनि भवितुम् अर्हति। तर्हि एतावत्पर्यन्तं व्याख्यानं कस्य? क्रियाविषयत्वाद् विधेः। ब्रह्मणः क्रियात्वं वर्तते वा? क्रियात्वं नास्ति, किन्तु सिद्धं भूतं ब्रह्म, परिनिष्ठितं वस्तु वर्तते ब्रह्म। उपसंहरति, इतः परं पूर्वपक्षस्य उपसंहारः। उपसंहरति तस्मात् इति मूलवाक्यं पठामि। तस्मात् कर्मापेक्षित कर्तृस्वरूप देवतादि प्रकाशनेन क्रियाविधिशेषत्वं वेदान्तानाम् इदम् अस्माभिः प्राक् उपपादितं वर्तते। अग्रिमं वाक्यं किम्? अथ प्रकरणान्तरभयात् इति आरभ्यते खलु? तत्र संगतिं वदन्ति। संगतिरपि इयम् अस्माभिः गतकक्षायां चिन्तिता एव वर्तते। अत्र इत्युक्ते वेदान्तवाक्यानां कर्मापेक्षित कर्तृस्वरूपबोधकत्वं भवतु, देवता प्रकाशनपरत्वं भवतु इति एका रीतिः वेदान्तानां प्रामाण्याय। किन्तु अत्र यदि अरुचिः अस्ति कस्यचित्, अरुचिः इत्युक्ते इमं पक्षं न इच्छन्ति,
न रोचयन्ते केचन कुतः न रोचयन्ते तत्र किं कारणम् अरुचिं प्रति किं कारणम् इत्युक्ते प्रकरणान्तर भयं वर्तते प्रकरणान्तर भयम् इत्यस्य कोऽर्थः इत्युक्ते कर्मकाण्डभागः अत्यन्तं दूरे वर्तते वेदान्तवाक्यानि बहु दूरे वर्तन्ते मध्ये व्यवधानं महद् वर्तते एकं प्रकरणमेव न इदम् इत्युक्ते कुत्रचित् कर्मस्वरूपबोधकं वाक्यमस्ति तत्र कर्तुः अपेक्षा वर्तते तत्र कर्तृस्वरूपं बोध्यते अत्र दूरे विद्यमानेन वेदान्तवाक्येन इत्युक्ते कथमिदम् उपपद्यते अत्यन्तं व्यवहितं प्रकरणं किल तत् अन्यत् प्रकरणम् इदम् अन्यत् प्रकरणं तर्हि प्रकरणान्तरभयात् इदमेव प्रकरणान्तरभयम् इति इत्यनेन विवक्षितमस्ति अत्र अरुचिकारणम् उक्त्वा पक्षान्तरमुपसङ्क्रामति पक्षान्तरस्य उपसङ्क्रमणम् उपन्यासं करोति भाष्यकारः कथम् अथ प्रकरणान्तरभयात् नैतदभ्युपगम्यते एतत् न अभ्युपगम्यते एतत् इत्युक्ते कर्म प्रतिपादक कर्मस्वरूपबोधकत्वं देवता प्रकाशनपरत्वम् एतद् यदि नाङ्गीकरोति भवान् तर्हि किं तव निकटे कोऽपि मार्गः अन्यः वर्तते वा वर्तते कः तथापि स्ववाक्यगत उपासनादि कर्मपरत्वम् अयमेव द्वितीयः पक्षः वर्तते वेदान्तेष्वेव उपासना विधयः सन्ति खलु तर्हि उपासनम् अपि एकं उपासना इति पदे कोऽपि दोषो नास्ति स्त्रीलिङ्गे अपि पदं प्रयोक्तुं शक्यते नपुंसकलिङ्गे अपि प्रयोक्तुं शक्यते उपासनम् अपि एकं मानसं कर्म इव खलु तत् सिद्धं वस्तु तु न तत्र उपासनं विधातुं शक्यते तर्हि एतादृश उपासनारूपकर्मपरत्वं वेदान्तवाक्यानां भवतु तदानीं प्रकरणान्तरभयं नास्ति समाने प्रकरणे ब्रह्मबोधकानि वाक्यानि सन्ति तस्मिन्नेव प्रकरणे उपासना विधायकानि वाक्यानि अपि सन्ति अतः प्रकरणान्तरभयं तु न आयाति इति आशयः पश्यन्तु अत्र अरुचिकारणम् उक्त्वा पक्षान्तरम् उपसङ्क्रामति अथेति पूर्णं वाक्यं पठामि अथ प्रकरणान्तरभयात् नैतदभ्युपगम्यते तथापि स्ववाक्यगत उपासनादि कर्मपरत्वम् इति इदानीं पूर्वपक्षिणां किं तात्पर्यम् इत्युक्ते कथञ्चित् इमं मार्गम् आश्रित्य वेदान्तानां प्रामाण्यं संरक्षितम् तेन पूर्वपक्षिणां को लाभः जातः प्रामाण्यं संरक्षितम् इति अस्तु नाम तिष्ठतु पूर्वपक्षिणां लाभः कः इत्युक्ते वेदान्तवाक्यानाम् उपासनापरत्वम् इति उक्तम् तर्हि वेदान्तवाक्यानि अपि स्वार्थे तात्पर्यवन्ती न किन्तु उपासनापरत्वं तेषां वर्तते पश्यन्तु सम्यक् ज्ञातव्यं वेदान्तवाक्यानाम् उपासनापरत्वं भवतु तदानीमेव प्रामाण्यं रक्षितुं शक्यते इति पूर्वपक्षिणा उक्तं तेन फलितं किं पर्यवसितः अर्थः कः इत्युक्ते वेदान्तानां यः स्वार्थः वर्तते खलु तत्र तात्पर्यं नास्ति किन्तु उपासनाकर्मणि तात्पर्यं वर्तते कथमिति उदाहरणम् एकं पश्यामः वायुर्वै क्षेपिष्ठा देवता इति अर्थवादवाक्यं वर्तते इदं यद् अर्थवादवाक्यं वर्तते अस्य स्वार्थः कः वायुः इति काचित् क्षिप्रगामिनी देवता अयमेव स्वार्थः वर्तते किन्तु अर्थवादवाक्यानां स्वार्थे तात्पर्यमस्ति वा वायुः क्षिप्रगामिनी देवता इति बोधयितुं तद्वाक्यम् आगतं वा न आगतं किन्तु किं बोधयितुम् आगतं वायव्यं श्वेतमालभेत इति वायुदेवताकं किञ्चित् कर्म वर्तते खलु तत्र देवता वायुः वर्तते तस्याः स्तुत्यर्थं तद्वाक्यम् आगतं तर्हि स्तुतौ तात्पर्यं वर्तते स्वार्थे तात्पर्यं नास्ति अर्थवादवाक्यानां स्वार्थे तात्पर्यं न भवति विधेयस्य स्तुतौ निषिद्धस्य निन्दायां वा तात्पर्यं भवति इति मीमांसकानां मर्यादा तर्हि स्वार्थे तात्पर्यं नास्ति तर्हि स्वार्थे तात्पर्यं नास्ति चेत् अस्य कोऽर्थः अर्थवादवाक्यानां स्वार्थे तात्पर्यं नास्ति इत्युक्ते स्वार्थं न प्रमापयन्ति तानि वाक्यानि यदर्थं तद्वाक्यम् आगतं यस्मिन् अर्थे तेषां वाक्यानां तात्पर्यं वर्तते तमेव अर्थं तानि बोधयन्ति इत्यर्थः स्वार्थे तात्पर्यं नास्ति चेत् स्वार्थबोधो तस्मात् न जायते इत्युक्ते स्वार्थबोधो भवति किन्तु तात्पर्यं नास्ति इति निश्चितं चेत् अस्य वाक्यस्य कोऽर्थः इत्युक्ते इदानीं पश्यन्तु पर्यवसितः अर्थः कः इति चिन्तनीयं वायुर्वै क्षेपिष्ठा देवता अस्य वाक्यस्य कोऽर्थः इत्युक्ते वायुः श्रेष्ठा इत्येव अर्थः वायुः क्षिप्रगामिनी देवता इति स्वार्थे तात्पर्यं नास्ति इति आशयः
तर्हि प्रकृतेपि वेदान्तानां स्वार्थे तात्पर्यं नास्ति, किन्तु उपासनाविधिशेषत्वम् उपासनापरत्वं वर्तते इत्युक्ते स्वार्थे तात्पर्यं नास्ति। तर्हि अद्वितीयं ब्रह्म वेदान्तेभ्यः सिद्ध्यति वा? नैव सिद्ध्यति। अद्वितीयं ब्रह्म यादृशं ब्रह्मणः स्वरूपं वेदान्तैः प्रतिपाद्यते इति अद्वैतिनाम् आग्रहः, तादृशं ब्रह्मस्वरूपं वेदान्तवाक्येभ्यः न सिद्ध्यति। कुतः? ब्रह्मणः स्वरूपं बोधयितुं तद्वाक्यं न आगतं। तस्य वाक्यस्य कुत्र तात्पर्यम्? उपासनायां वा तात्पर्यं, कर्मविधिशेषत्वं वा अस्तु, यत्र तात्पर्यमस्ति तदेव बोधयति। प्रत्यगभिन्नं जीवादभिन्नं ब्रह्म बोधयितुम् इदं वाक्यं नैव आगतम्, तत्र तात्पर्यं नास्ति। तर्हि तदानीं यदा प्रमाणान्तरविरोधो भवति, प्रत्यक्षादिभिः प्रमाणैः यदा जगतः सत्यत्वमस्ति इति उच्यते, जीवस्य परमात्मनः सकाशात् भेदः अस्ति इति उच्यते, तदानीं वेदान्तवाक्येन किं कर्तुं शक्यते? किमपि कर्तुं न शक्यते। यादृशं ब्रह्मणः स्वरूपं प्रमाणान्तरेण व्यवस्थापितं, ब्रह्मणः इत्युक्ते आत्मनः, यादृशम् आत्मस्वरूपं प्रमाणान्तरेण व्यवस्थापितं तत् तथैव स्वीकर्तव्यमस्ति। अहं कर्ता इति प्रतीयते वा? तर्हि आत्मनि कर्तृत्वमस्ति इति स्वीक्रियताम्। अहं भोक्ता इति प्रतीयते वा? तर्हि आत्मनि भोक्तृत्वमस्ति इति स्वीक्रियताम्। तत्सर्वं नास्ति, निर्गुणं प्रत्यगभिन्नं ब्रह्म वेदान्तवाक्येभ्यो न सिद्ध्यति। अयं पूर्वपक्षिणाम् आशयः, गुप्तः आशयः वर्तते, सर्वैः ज्ञातव्यः। वेदान्तानां प्रामाण्यं भवतु इत्येतदर्थम् उपासनापरत्वं यदि उच्यते, तर्हि यादृशम् आत्मस्वरूपम् अस्माभिः अद्वैतिभिः विवक्षितमस्ति तादृशम् आत्मतत्त्वं वेदान्तवाक्येभ्यो न सिद्ध्यति। यतोहि आत्मस्वरूपं बोधयितुं वेदान्तवाक्यानि न आगतानि, किन्तु उपासनापरत्वं तेषां वर्तते इति आशयेन अग्रिमा पङ्क्तिः योजनीया वर्तते। पश्यन्तु, एवञ्च सति, एवं यदि वेदान्तानां प्रामाण्य संरक्षणाय उपासनापरत्वं भवता उच्यते तर्हि इत्यर्थः। एवञ्च सति उक्तरूपे ब्रह्मणि शब्दस्य अतात्पर्यात्, एतावत्पर्यन्तं शुद्धबुद्धमुक्तस्वभावं प्रत्यगभिन्नम् एकमेव अद्वितीयं ब्रह्म इति त्वया उच्यमानमस्ति खलु, तत् उक्तरूपं ब्रह्म। एवञ्च सति उक्तरूपे ब्रह्मणि शब्दस्य अतात्पर्यात्, शब्दः इत्युक्ते वेदान्तवाक्यं, तात्पर्येण एतादृशं ब्रह्म बोधयति वा? न। कुत्र तात्पर्यम्? उपासनायां तात्पर्यमिति त्वया इदानीम् अङ्गीकृतं। तर्हि किं स्यात्? एवञ्च सति उक्तरूपे ब्रह्मणि शब्दस्य अतात्पर्यात् प्रमाणान्तरेण यादृशं रूपम् अस्य व्यवस्थाप्यते, प्रमाणान्तरेण यादृशम् अस्य रूपं व्यवस्थाप्यते, न तत् शब्देन विरुध्यते। तर्हि शब्दप्रमाणेन तस्य विरोधः कर्तुं न शक्यते। जीवात् भिन्नः आत्मा प्रतीयते वा अन्यैः प्रमाणैः? तर्हि वेदान्तवाक्यं तस्य विरोधं कर्तुं न क्षमते। कुतः? वेदान्तवाक्यम् आत्मस्वरूपं बोधयितुं नैव आगतं। वेदान्तवाक्यानां तु उपासनापरत्वं त्वया स्वीकृतं वर्तते, अतः शब्देन तत्र विरोधः न कर्तुं शक्यते इति आशयः। पश्यन्तु, एवञ्च सति उक्तरूपे ब्रह्मणि शब्दस्य अतात्पर्यात् प्रमाणान्तरेण यादृशम् अस्य रूपं व्यवस्थाप्यते, न तत् शब्देन विरुध्यते। कुतः? तस्य उपासनापरत्वात्, शब्दस्य उपासनापरत्वात्, उपासनायामेव शब्दस्य तात्पर्यं वर्तते, न उक्तरूपे ब्रह्मणि। समारोपेणापि समारोपेण च उपासनायाः उपपत्तेः अहं ब्रह्मास्मि तत्त्वमसि इति वेदान्तवाक्येन बोधितम्। अनेन जीव ब्रह्म अभेदः ज्ञायते इति वेदान्तिनः वदन्ति, किन्तु इदानीं यदि उपासनायां तात्पर्यमस्ति तर्हि आरोपेण उपासनं खलु कर्तव्यं। वस्तुतः जीवः ब्रह्म न, किन्तु जीवेन एवं चिन्तनीयम्, अहं ब्रह्म अस्मि, अहं ब्रह्म अस्मि इति चिन्तनमात्रं कर्तव्यम्। आरोपेणापि उपपद्यते खलु, वस्तुस्थितिः नापेक्षिता। अहं ब्रह्म अस्मि चेदेव अहं ब्रह्म अस्मि इति मया चिन्तयितुं शक्यते वा? इदानीं सर्वत्र उपासनायां किं उच्यते? बहूनि उपासनावाक्यानि सन्ति खलु। तत्र सालग्रामे विष्णुबुद्धिः इति चिन्त्यताम्। सालग्रामः इत्युक्ते पाषाणखण्डविशेषः सः। तत्र विष्णुत्वम् अस्माभिः चिन्तनीयं, ध्येयं वर्तते। तदर्थं सालग्रामे विष्णुत्वम् अपेक्षितं वा? विष्णुत्वं सालग्रामे अस्ति वा? सालग्रामे तु पाषाणत्वमेव वर्तते, किन्तु तत्र विष्णुत्वम् अस्माभिः चिन्तनीयं वर्तते। तदर्थं सालग्रामस्य वास्तविकं विष्णुत्वं नापेक्षितम्, आरोपेणापि उपासनम् उपपद्यते।
आरोपेण समारोपेणापि उपासनम् उपपद्यते इत्यस्य अयमर्थः। तद्वत् वेदान्तवाक्यानि यदि उपासनापराणि ब्रह्म बोधयितुं न आगतानि आत्मस्वरूपं बोधयितुं न आगतानि तर्हि अहं ब्रह्मास्मि तत्त्वमसि इत्यत्र किं क्रियताम् इत्युक्ते उपासनं खलु विवक्षितं। तर्हि अहं वस्तुतः ब्रह्म न, किन्तु मया तथा चिन्तनं कर्तव्यम् इति मया चिन्तयितुं शक्यते खलु। ब्रह्मत्व अभाववति मयि ब्रह्मत्व चिंतनं मया कर्तव्यम्। अहं ब्रह्मास्मि अहं ब्रह्मास्मि अहं ब्रह्मास्मि इति उपासना कर्तुं शक्यते। तदर्थं वस्तुस्थितिः तथैव अपेक्षिता इति नास्ति। तदेव अस्यां पङ्क्तौ उक्तम्। एवञ्च सति उक्तरूपे ब्रह्मणि शब्दस्य अतात्पर्यात् प्रमाणान्तरेण यादृशम् अस्य रूपं व्यवस्थाप्यते न तच्छब्देन विरुध्यते। तस्य इत्युक्ते शब्दस्य उपासनापरत्वात् समारोपेण च उपासनायाः उपपत्तेः। तत्र आरोपं कृत्वापि उपासना निष्पद्यते, उपासना स्वरूपसिद्धिर्भवति। तदर्थं वास्तविकं ब्रह्मत्वम् आत्मनः अपेक्षितमिति नास्ति। प्रकृतम् उपसंहरति, पूर्वपक्षस्य उपसंहारः। प्रकृतम् उपसंहरति तस्मात् न इति। मूले किमस्ति? तस्मात् न ब्रह्मणः शास्त्रयोनित्वम् इति पूर्वपक्षस्य उपसंहारः। इतः परं सिद्धान्तस्य आरम्भः वर्तते। सूत्रेण सिद्धान्तयति। पूर्वपक्षस्तु उत्सूत्रः आसीत्, इदं सिद्धान्तस्तु सूत्रेण उपस्थाप्यते भगवता बादरायणेन। सूत्रेण सिद्धान्तयति एवं प्राप्ते उच्यते तत्तु समन्वयात् इति। इदं सूत्रम्। तु शब्दः पूर्वपक्षव्यावृत्त्यर्थः, तदेतद् व्याचष्टे तु शब्दः इति। तत्तु समन्वयात्, तु शब्देन पूर्वपक्षः निराकृतो वेदितव्यः इति तस्य अर्थः। तु शब्दः पूर्वपक्षव्यावृत्त्यर्थः। तत् इति उत्तरपक्षप्रतिज्ञां विभजते। इदानीं पूर्वपक्षिणां प्रतिज्ञा का? ब्रह्मणः शास्त्रयोनित्वं नास्ति इति प्रतिज्ञां कृत्वा तैः सम्यक् उपपादनं कृतम्। इतः परं तत्तु समन्वयात् इत्यनेन तत् इति प्रतिज्ञां बोधयितुं तत्र पदं वर्तते। समन्वयादिति तु हेतुः वक्तव्यः। तत् इत्यनेन कथं प्रतिज्ञा लभ्यते इत्युक्ते कस्यचित् पदस्य अनुषङ्गः कर्तव्यः, कस्यचित् पदस्य अध्याहारः कर्तव्यः इति अस्माभिः प्राक् चिन्तितं खलु। तदनुसारेण तद् ब्रह्म शास्त्रयोन्येव। कुतः? समन्वयात् इति तत्र अवयवाः इत्युक्ते पञ्च अवयवाः अस्माभिः निर्वक्तव्याः सन्ति। पश्यन्तु, तत् इति उत्तरपक्षप्रतिज्ञां विभजते। तद्ब्रह्म सर्वज्ञं सर्वशक्ति जगदुत्पत्तिस्थितिलयकारणं वेदान्तशास्त्रादेव अवगम्यते। प्रतिज्ञावाक्यमिदं तत् ब्रह्म शास्त्रयोन्येव इति प्रतिज्ञा। इतः परं कथं समन्वयात् इति मूले वर्तते। तत्र समीचीनं व्याख्यानं कृतं। पूर्वपक्षी कर्कशाशयः पृच्छति कथम् इति। इत्युक्ते मीमांसकः तत्र किं चिन्तयति? सिद्धे वस्तुनि वेदवाक्यस्य प्रामाण्यं भवतु इत्येतदर्थं मम शास्त्रे उपायः एव नास्ति खलु। मदीये शास्त्रे पूर्वमीमांसाशास्त्रे तादृशः कोऽपि उपायो नास्ति येन सिद्धस्य वस्तुनः बोधनं क्रियते चेदपि वेदवाक्यस्य प्रामाण्यं रक्षितुं शक्यते। अतः तस्य आशयः अत्यन्तं कर्कशः वर्तते। कथम् इति पृच्छति। कर्कशाशयः पूर्वपक्षी मीमांसकः पृच्छति इति व्याख्यानं कृतं। पश्यन्तु, पूर्वपक्षी कर्कशाशयः पृच्छति कथम् इत्युक्ते कः सः प्रकारः? मम शास्त्रे तु तादृशः प्रकारः एव नास्ति इति आशयः। कुतः प्रकारात् इत्यर्थः। सिद्धान्ती स्वपक्षे हेतुं प्रकारभेदम् आह एकः प्रकारविशेषः अस्मदीये शास्त्रे यः वर्तते इति सः मया इतः परम् उच्यते इति सिद्धान्ती वदति। प्रकारभेदः इत्युक्ते प्रकारविशेषः। मीमांसकानां शास्त्रे तादृशः प्रकारविशेषः न स्यात्। मम शास्त्रे तु वर्तते। सिद्धान्ती स्वपक्षे हेतुं कुतः प्रकारादिति पृष्टं खलु। कः सः प्रकारः? तर्हि तादृशः प्रकारविशेषः मया उच्यते। प्रकारभेदम् आह समन्वयात् इति। सम्यक् अन्वयः समन्वयः इति वर्तते। सम्यक् अन्वयः समन्वयः। तत्र विवरणरीतिः अन्या, भामतीरीतिः अन्या इति ज्ञातव्यम्। अन्वयः नाम बोध्यमानः अर्थः। तत्र अन्वयबोधः इति व्यवहारः अस्ति खलु। तर्हि अन्वयः इत्यनेन बोध्यमानः अर्थः।
तत्र सम्यक्त्वं वर्तते इत्युक्ते तात्पर्यं वर्तते, बोध्यमाने अर्थे तात्पर्यं वर्तते। समन्वयः इत्यस्य अयमर्थः तदेव वदन्ति, पश्यन्तु, सम्यक् अन्वयः समन्वयः तस्मात्। इदानीम् अन्वये सम्यक्त्वं वर्तते इत्युक्ते किं वर्तते? तात्पर्यं वर्तते इत्यर्थः। तात्पर्यं सम्यक्त्वम् अत्र विवक्षितम् इति कल्पतर्पादौ व्याख्यानं कृतं वर्तते। इतः परं तत्र हेतुः निर्दिष्टः, उपपादनं तु कर्तव्यमस्ति। एतदेव विभजते इत्युक्ते विभागभाष्यम् इतः परं ग्रहणकवाक्यं जातं, समन्वयात् सम्यक् अन्वयः समन्वयः इति जातम्। इतः परं तस्य उपपादनं कर्तव्यम्। एतदेव विभजते सर्वेषु हि वेदान्तेषु इति। मूले किं वर्तते? सर्वेषु हि वेदान्तवाक्येषु वाक्यानि तात्पर्येण एतस्य अर्थस्य प्रतिपादकत्वेन समनुगतानि इति वर्तते। पश्यन्तु, वेदान्तेषु यानि यानि वाक्यानि सन्ति सर्वेषामपि वाक्यानां ब्रह्मण्येव तात्पर्यं, तात्पर्येण ब्रह्मैव बोधयन्ति, न तु उपासनं बोधयन्ति इति स्थितिः। तर्हि अस्य अर्थस्य प्रतिपादकत्वेन समनुगतानि सन्ति इमानि वाक्यानि। कानि तानि वाक्यानि इति सर्वासु शाखासु प्रसिद्धानि वाक्यानि अत्र भगवत्पादैः सङ्गृहीतानि सन्ति। सदेव सौम्येदमग्र आसीत् एकमेवाद्वितीयम् आत्मा वा इदमेक एवाग्र आसीत् तदेतद् ब्रह्म अपूर्वम् अनपरम् अनन्तरम् अबाह्यम् अयमात्मा ब्रह्म सर्वानुभूः ब्रह्मैवेदममृतं पुरस्तात् इत्यादीनि सर्वासु शाखासु प्रसिद्धानि स्थलानि अत्र उदाहृतानि सन्ति। पश्यन्तु, भामतीं पठामि। वेदान्तानाम् ऐकान्तिकीं ब्रह्मपरताम् आचिख्यासुः बहूनि वाक्यानि उदाहरति सदेव इति। ब्रह्मपरता वेदान्तानां वर्तते। तादृशीं ब्रह्मपरतां वक्तुं बहूनि वाक्यानि उदाहरति। ऐकान्तिकीम् अनैकान्तिकः, अस्माभिः तर्कसङ्ग्रहादिकं पठितमस्ति चेत् सव्यभिचारी हेतुः अनैकान्तिकः इत्युच्यते। इत्युक्ते यत्र व्यभिचारो वर्तते तत्र अनैकान्तिकत्वं वर्तते। तर्हि ऐकान्तिकत्वं वर्तते इत्यस्य अर्थः नियमेन इति अर्थः। कुत्रापि व्यभिचारो नास्ति, सर्वेषां वेदान्तानां ब्रह्मपरत्वमेव वर्तते, कुत्रापि व्यभिचारो नास्ति इति बोधयितुं वेदान्तानाम् ऐकान्तिकीं ब्रह्मपरताम् आचिख्यासुः भगवान् भाष्यकारः बहूनि वाक्यानि उदाहरति सदेव इति। तत्र अस्माभिः क्रमेण बहूनि वाक्यानि पठितानि किल। तत्र यतो वा इमानि भूतानि इत्यादि इति वाक्यं तु न पठितम्, अतः तत्र भामतीकारैः किञ्चित् लिख्यते। यतो वा इमानि भूतानि इति तु वाक्यं पूर्वम् उदाहृतं जगदुत्पत्तिस्थितिनाशकारणम् इति च इह स्मारितम् इति न पठितम्। इदं वाक्यं पूर्वं भाष्यकारैः जन्माद्यधिकरणे कण्ठतः एव उदाहृतं वर्तते। अत्र तु तद्ब्रह्म सर्वज्ञं सर्वशक्ति जगदुत्पत्तिस्थितिलय कारणम् इति च उक्तं। तर्हि इदम् उक्तं खलु, तर्हि इदमपि वाक्यं स्मृतं भवति, बुद्धिस्थं भवति, अतः न पठितं, स्मारितम् इति कृत्वा न पठितं। यतो वा इमानि भूतानि इति तु वाक्यं पूर्वम् उदाहृतं जगदुत्पत्तिस्थितिनाशकारणम् इति च इह स्मारितम् इति न पठितम्, इति कृत्वा न पठितम् अत्र। इतः परं कथम् अद्वितीये ब्रह्मणि तात्पर्यमस्ति इति एकं स्थलं प्रदर्श्य निरूपणम् इतः परं क्रियते। तात्पर्यग्राहकानि लिङ्गानि कानिचित् सन्ति, अस्माभिः कदाचित् पूर्वं ज्ञातानि एव स्युः। उपक्रमोपसंहारौ अभ्यासः अपूर्वता फलम् अर्थवादः उपपत्तिः इति इमानि षट् तात्पर्यग्राहकानि लिङ्गानि सन्ति इति स्थितिः। तर्हि एकं लिङ्गम् आदाय प्रकृते तात्पर्यं कथं निर्णेयम् इति पूर्वमीमांसकानाम् एकं दृष्टान्तम् आदाय अनन्तरं सदैव सौम्य इदमग्रासीत् इत्यत्र कथं तात्पर्यनिर्णयः, उपक्रमोपसंहारयोः कथम् एकवाक्यता वर्तते, एतत् सर्वं वयं श्वस्तनकक्षायां पठामः इति उक्त्वा विरमामि। यदि प्रश्नाः सन्ति तर्हि अवश्यं पृच्छन्तु इति निवेदयामि। हरिः ओम्। बहु क्लिष्टमासीत् इति प्रतीयते वा?
प्रणामः आचार्य। विश्वनाथः इतः वक्ष्यामि। आचार्यः उच्चैः वदन्तु, न श्रूयते। इदानीं श्रूयते वा? इदानीं श्रूयते वा? एकनिमिषम्। इदानीं श्रूयते वा? इदानीं श्रूयते। तत्र तात्पर्यनिर्णयार्थम् उपक्रमोपसंहारो इत्यादयः उपायाः ये उक्ताः, तेभ्यः एव उपायेभ्यः यत्र क्वचित् उपनिषत्सु कथाभागाः आगच्छन्ति तत्रापि एवमेव निर्णयः क्रियते वा, अथवा तत्र उपायान्तरमस्ति वा? न न न, तात्पर्यग्राहकलिङ्गानामेव उपादानं कृत्वा निर्णयः सर्वत्रापि, किं बहुना केवलम् उपनिषत्सु इति नास्ति, पुराणेष्वपि कुत्रापि तात्पर्यनिर्णयः कर्तव्यः चेत् इमानि लिङ्गानि एव उपजीव्यानि भवन्ति। यतोहि सर्वत्रापि दर्शनशास्त्रेषु अध्यात्मशास्त्रेषु तत्र कथासु तात्पर्यं न भवति, किञ्चित् विवक्षितं तात्पर्यम् अन्यत्रैव भवति, तत् कथामुखेन उच्यते इति। अतः सर्वत्रापि तात्पर्यग्राहकानि लिङ्गानि अस्माभिः आलोचनीयानि, तत्र शाब्दन्यायाः सर्वेपि आलोचनीयाः, पूर्वोत्तरमीमांसयोः व्युत्पादिताः न्यायाः आलोचनीयाः, इत्थमेव तात्पर्यनिर्णयः क्रियते इति स्थितिः। धन्यवादः। आचार्यः, अत्र तात्पर्यनिर्णय विषये, लिङ्गैः निर्णयविषये सर्वैः दार्शनिकैः ऐकमत्यम् अस्ति वा न वा इति प्रश्नः। यतोहि सर्वे वदन्ति वयमपि तात्पर्यलिङ्गानि स्वीकृत्य एव निर्णयं कुर्मः इति सर्वे वदन्ति, किन्तु विपरीतगतिः वर्तते एव। अतः तात्पर्यलिङ्ग तस्य चरितार्थत्वे ऐकमत्यम् अस्ति वा इति प्रश्नः, अस्ति वा न वा इति। इदानीं सर्वैः दार्शनिकैः इति भवद्भिः उक्तं, सामान्यतः मीमांसकानामेव अयं प्रधानः विचारणीयः विषयः वर्तते। वाक्यानां तात्पर्यं कथं निर्धारणीयम् इत्येतदर्थं मीमांसाद्वयं प्रवृत्तं वर्तते। तर्हि प्राधान्येन तच्छास्त्रज्ञाः एव तात्पर्यविचारं कुर्वन्ति। नैयायिकादिभिस्तु प्रमाणविचारे एव तत्र तेषां तदेव बोधयितुम् आग्रहः वर्तते। अतः तेषां विषये तु तात्पर्यग्रहणार्थम् इमान्येव लिङ्गानि तैः उपादीयन्ते वा इति तु मया इत्थमेव इति वक्तुं न शक्यते। किन्तु यथा भवन्तः उक्तवन्तः, तत्र विशिष्टाद्वैतिनः सन्ति, द्वैतिनः सन्ति, शक्तिविशिष्टाद्वैतिनः सन्ति, एते सर्वेपि वेदविचारार्थं मीमांसां कुर्वन्ति, विचारं कुर्वन्ति खलु। तैः सर्वैः अपि इदमुच्यते, अस्माभिः अपि तात्पर्यम् इत्थमेव निर्णीतं वर्तते। तदानीं पृथक् अस्माभिः विचारणीयं, तैः तात्पर्यलिङ्गम् उदाहृतं वर्तते वा, तात्पर्यलिङ्गाभासः उदाहृतो वा इति अन्या चर्चा काचित् कर्तव्या भविष्यति। अस्तु अस्तु, यतोहि लिङ्गानि उपयुज्य एव सर्वैः निर्णयः क्रियते, किन्तु तस्मिन् निर्णये तु विपरीतगतिरस्ति, अतः पृष्टं मया। एवं, सम्यक् सम्यक्। सर्वेपि वदन्ति, वयमपि सर्वेपि वदन्ति वयं लिङ्गानि उपयुज्य एव निर्णयं कृतवन्तः इति। किन्तु कैः सम्यक् तात्पर्यलिङ्गानां तत्र उपयोगः कृतः, कैश्च तत्र भ्रान्तम् इति तु अन्येन विचारेण निर्णयं भविष्यति। अस्तु आचार्य। अनिर्वाच्या विद्याद्वितय सचिवस्य प्रभवतो विवर्तायस्यैते वियदनिलतेजो भवनयः यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्मा परिमितसुखज्ञानममृतम्।